निवर्तते अथ प्रमेयस्य मुनेर्वचनमुत्तमं श्रुत्वा पुरुषचात्तोलः प्रत्युवाच शुभांगिरम् अल्पवीर्या यदा यक्षे श्रूयते मुनिपुङ्गव कथं नागसहस्रस्य धारयत्य बलाबलम् इत्युक्तम् इत्युक्तं वचनं श्रुत्वा राघवस्यामितौजसः हर्ष हर्षयन् सलक्ष्मया वाच सलक्ष्मण सलक्ष्मणमिदं सलक्ष्मणमरिन्दमं विश्वामित्रो ब्रवीत् वाक्यं श्रुणु येन बलोत्कट वरदान कृतं वीर्यं धारयत्य बलाबलम् पूर्णमासीत् महायक्षः सुकेतुं नाम वीर्यवान् अनवद्य शुभाचारस्य च देवे महातपः पितामहस्तु सुग्रीवस्तस्य यक्षपतेस्तदा कन्यारत्नन्दनो रामताटकान् नाम नामतः ददो नागसहस्रस्य वरं च अस्याः पितामहः तस्यैव पुत्रं यक्षाय ददो चासु महायशाः तां तु बालां विवर्धन्तीं रूपयौवनशालिनीं जम्भपुत्रस्य सुन्दाय ददो भार्यां इसि यशस्विनीं कस्यचित्वथ कालस्य यक्षे पुत्रं यजायत आरीचन्नाम दुर्धर्षं यस्या पात्राक्षसो भवात् सुन्देतिनिहिते रामागस्य मृषितत्वं ताटकाघ पुत्रेण प्रधर्षेतुमिच्छति भक्षार्थं जात संरम्भाज् गर्जन्ति साक्षधावता आपतन्तीं तु तान् दृष्ट्वा अगस्त्यो भगवान् ऋषिः राक्षसत्वं भजस्वेति मारीचं व्याजहारसः अगस्त्य परमामर्षः ताटकामपि शप्तवान् पुरुषादि महायक्षे विकृतादिकृतानना इदं रूपं विहायास्तु विहायासु दारुणं रूपमस्तु ते सैषा शापकृतामर्षात् सैषा शापकृतामर्षाताटका क्रोधमुच्चिता देशमुत्साद यक्ष्येनम् अगस्त्याचरितं शुभम् एनां राघव दुर्वृत्तां यक्षे परमदारुणां गोब्राह्मणहितार्थाय जहि दुष्टमनार्जुष्टपराक्रमं न ह्येनां शापसंसृष्टां कश्चिद् उत्सहते पुमान् निहन्तं त्रिषु लोकेषु त्वामृते रघुनन्दन न हि ते स्त्रीवध कृते घृणा कार्या नरोत्तमा चातुर्वर्ण्य हितार्थं हि कर्तव्यं राजसूदना नृशंसमनृशं वस्मा अनृशंसं वा प्रजारक्षणकारणात् पातकं वा सदोषं वा कर्तव्यं रक्षता सदा राज्यभारनियुक्तानां एष धर्मः सनातनः अधर्म्याञ्जहि काकत्स्था धर्मो यस्यां न विद्यते श्रूयते हि पुरा शक्रो राजपुत्रैर्महात्मभिः अधर्मसहितानाद्यो हताः पुरुषसत्तमैः तस्मादेनां घृणां त्यक्त्वा जहि मच्छासनात् नृपा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चविंशः सर्गः राक्षसी क्रोधमूर्छिता श्रुत्वा नाभ्य